श्री परमात्मने नमः श्री परमात्मने नमः अथ पंचदशो अध्यायः अथ पंचदशो अध्यायः श्री भगवान वाच श्री भगवान वाच ऊर्ध्वमूल मधः शाखम् अश्वत्थम् प्राहुरव्ययम् अश्वत्थम् प्राहुरव्ययम् छन्दांसि यस्य पर्णानि छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित् यस्तं वेद स वेदवित् अधश्चोर्ध्वम् प्रसृतास्तस्य शाखा अधश्चोर्ध्वम् प्रसृतास्तस्य शाखा गुणप्रवृद्धा विषयप्रवालः गुणप्रवृद्धा विषयप्रवालः अधश्च मूलान्यनुसन्ततानि अधश्च मूलान्यनुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके कर्मानुबन्धीनि मनुष्यलोके न रूपमस्येह नान्तो न चादिर्न च सम्प्रतिष्ठा नान्तो न चादिर्न च सम्प्रतिष्ठा अश्वत्थमेनम् सुविरूढमूलम् अश्वत्थमेनम् सुविरूढमूलम् असङ्गशस्त्रेण दृढेन चित्वा असङ्गशस्त्रेण दृढेन चित्वा ततः पदम् तत् परिमार्गितव्यम् ततः पदम् त्वत् परिमार्गितव्यम् यस्मिन् गतान् निवर्तन्ति भूयः यस्मिन् गतान् निवर्तन्ति भूयः तमेव चाद्यम् पुरुषम् प्रपद्ये तमेव चाद्यम् पुरुषम् प्रपद्ये यतः प्रवृत्तिः प्रसुता पुराणी प्रवृति प्रसुता पुराणी निर्माण मोहाजित संग दोषा निर्माण मोहाजित संग दोषा नित्या विवृत्ति कामः अध्यात्मनिद्रा विनिवृत्तकामः द्वन्द्वैर्विमुक्ताः सुख दुःखसंज्ञैर्द्वन्द्वैर्विमुक्ताः सुख दुःखसंज्ञैर् गच्छन्त्य तत् गच्छन्त्य पदमौ व्ययम् तत् न तद्भास यते सूर्यो तद्भास यते सूर्यो न शशाङ्को न पावकः शशाङ्को न पावकः यद्गत्वान् निवर्तन्ते यद्गत्वा निवर्तन्ते तद्धाम परमं मम परमं मम ममैवांशो जीवलोके ममैवांशो जीवलोके जीवभूतः सनातनः जीवभूतः सनातनः मनःश षष्ठान्द्रियाणि मनःषष्ठानिन्द्रियाणि प्रकृतिस्थानि कर्षति प्रकृतिस्थानि कर्षति शरीरं यदवाप्नोति शरीरं यदवाप्नोति यच्चाप्युत्क्रामतीश्वरः यच्चाप्युत्क्रामतीश्वरः गृहीत्वैतानि संयाति गृहीत्वैतानि त्वैतानि संयाति वायुर्गन्धानि वाशयात् वायुर्गन्धानि वाशयात् श्रोत्रम् स्पर्शनं च श्रोत्रम् चक्षुःस्पर्शनम् घ्राणमेव च घ्राणमेव अधिष्ठाय मनश्चायम् अधिष्ठायनश्चायम् विषयानुपसेवते क्रामन्तम् स्थितं वापि उत्क्रामन्तं स्थितं वापि भुञ्जानं भुञ्जानं वा वा भुञ्जानम् विमूढानानुपश्यन्ति विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः पश्यन्ति ज्ञानचक्षुषः यतन्तो योगिनश्चैनं यतन्तो योगिनश्चैनं पश्यन्त्यात्मन्यवस्थितम् पश्यन्त्यात्मन्यवस्थितम् यतन्तो प्यकृतात्मानो तन्त्रोऽप्यकृतात्मानो नैनं पश्यन्ति चेतसः नैनं पश्यन्ति चेतसः यदादित्यगतं तेजो यदादित्यगतं तेजो जगद्भास यते यतेऽखिलम् जगद्भाषयतेखिलम् यच्चन्द्रमसि यच्चाग्नौ यच्चन्द्रमसि यच्चाग्नौ तत् तेजो विद्धिमामकम् तेजो विद्धिमामकम् गामाविष्य च भूतानि गामाविष्यच भूतानि धारायाम्य हम मोजसा धारायाम्यह मौजसा पुष्ण चौषधि सर्वाष्णा चौषधि सर्व सोमो भूत्वा रसात्मकः सोमो अहम् रमक अहम वैश्वान भूत अहम वैश्वान भूत प्राणीना देहमाश्रि प्राणीना देहमाश्रि प्राणापान सयुक्त प्राणापानसमायुक्तः समायुक्तः पचाम्यन्नम् चतुर्विधम् पचाम्यन्नम् चतुर्विधम् सर्वस्य चाहम् हृदि सन्निविष्टो सर्वस्य चाहम् हृदि सन्निविष्टो मत्तः स्मृतिर्ज्ञान च मत्तः स्मृतिर्ज्ञान च वेदैश्च सर्वैरहमेव वेद्यो वेदैश्च सर्वैरहमेव वेद्यो वेदान्त विदेव चाहम् वेदान्त चाहम् द्वाविमौ पुरुषौ लोके द्वाविमौ पुरुषौ लोके क्षरश्चाक्षर एव च क्षरश्चाक्षर एव च क्षरः सर्वाणि भूतानि क्षरः सर्वाणि भूतानि कूटस्थोऽक्षर उच्यते कूटस्थोऽक्षर उच्यते उत्तम पुरुषस्वन्य उत्तम पुरुषस्वन्य परमात्मेुदावृत परमात्मेुदावृत यो लोकत्रयमाविश्य यो ईश्वरः बिभर्तव्यय ईश्वरः बिभर्तव्ययश्वर यस्मात्मती तो हम यस्मात्मती तो हम अक्षरादि लोके वेदे चोस्मी लोके वेदे प्रथितः पुरुषोत्तमः प्रथितः पुरुषोत्तम व्यो मामेवमसम्मूढो यो मामेव जानाति पुरुषोत्तमम् जानाति पुरुषोत्तमम् सः सर्वविद्भजति माम् सः सर्वविद्भजति माम् सर्वभावेन भारत सर्वभावेन भारत इति गुह्यत्तमम् शास्त्रम् इति गुह्यतमम् शास्त्रम् इदमुक्तं मयानः इदमुक्तं मयानख एतद्बुद्ध्वा बुद्धिमान् स्यात् एतद् बुद्ध्वा कृत कृत्यश्च भारत कृत कृत्यश्च भारत इति श्रीमद्भगवद्गीतासु इति श्रीमद्भगवद्गीतासु उपनिषत्सु उपनिषत्सु ब्रह्मविद्यायाम् ब्रह्मविद्यायाम् योगशास्त्रे योगशास्त्रे श्रीकृष्णार्जुनसंवादे श्रीकृष्णार्जुनसंवादे पुरुषोत्तमयोगो नाम पुरुषोत्तमयोगो पंचदशो अध्याय पंच अध्यायः